देवी सर्वमंगलां तयोस्सां स्मरणात् पुंसां सर्वतो जयमंगलौ शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजौ प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे त्र्यङ्गिरिं स्मरामि यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भवति त्रिवाणी ततिर्मतिर्मम स्मृते सकलकल्याणभाजनमित्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरि सर्वधा सर्वकार्येषु नास्ति तेषां मङ्गलौ येषां हृदयोऽस्तु भगवान् मङ्गलायतनं हरिः रामस्तेषां जयस्तेषां कुतस्तेषां पराभवः तेषामिन्दीवरस्यामो हृदयोऽस्तो जनार्दन आपदामापहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामौ भोजो भोजो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी गौरी नमोस्तुते। మీ దగ్గర నక్షత్రం ఆ పసుపు గణపతి దగ్గర రెండు వేస్తా ఉండండి, అయిపోతే మళ్ళీ తీసుకోండి, తక్కువ తక్కువే వాడండి.